लोक उजागर रामदूत अतुलित
सुयज्ञविनाशकलिङ्गं तत्प्रणमामि सदा शिवलिङ्गम् कुङ्कुमचन्दनलेपितलिङ्गं पङ्कजहार सुशोभितलिङ्गम् सञ्चितपापविनाशकलिङ्गं तत्प्रणमामि सदा शिवलिङ्गम् दुर्गी प्रचोदयात् ओम वीरभद्राय विद्महे खड्गहस्ताय धीमहि तन्नो वीरभद्रः प्रचोदयात् ओम तत्पुरुषाय विद्महे चक्रतुण्डाय धीमहि तन्नो नन्दिः प्रचोदयात् आत्मदर्शनमस्कारं यानि कान्यपापानि जन्मान्तरकृतानि च तानि तानि पुनस्सञ्चयक्षणे पदे पदे पापोऽहं पापकर्माहं पापात्मा पापसम्भवः राजमां कृपया देव शरणागतोत्तर अन्याशयं नास्ति त्वमे तस्मात् कामिनः भावेन रक्ष रक्ष रामचंद्र स्वामी देवताभ्यो नमः रक्ष रक्ष श्री आंजनेय स्वामी देवताभ्यो नमः रक्ष रक्ष श्री सांब सदाशिव देवताभ्यो नमः रक्ष रक्ष श्री वीरभद्र स्वामी देवताभ्यो नमः आत्मदर्शन नमस्कारां समर्पयामि।